वाममस्मभ्यगुं सावीः सावीरस्मभ्यं वामं वाममस्मभ्यगुं सावीः अस्मभ्यगुं सावीः सावीरस्मभ्यमस्मभ्यगुं सावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य वामस्य हि क्षयस्य हि वामस्य वामस्य हि क्षयस्य क्षयस्य हि क्षयस्य देवदेव क्षयस्य हि क्षयस्य देव क्षयस्य देव भूरेर्भूरेर्देव क्षयस्य देव भूरे भूरेर्देवदेव भूरेरया भूरेर्देवदेव भूरेरया भूरेर्भूरेरया धिया धियाया भूरेर्भूरेरया धिया धियाया धिया वामभाजो धियाया धिया वामभाजः वामभाजो धिया धिया वामभाजस्याम वामभाजो धिया धिया वामभाजस्याम वामभाजो वामभाज इति वामभाजः श्यामेति श्याम नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं विष्णोर्विष्णोर्नुकं वीर्याणि नुकं वीर्याणि प्रप्रवीर्याणि नुकं वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचं प्रवीर्याणि वीर्याणि प्रवोचं प्रप्रवोचं यो वोचं प्रप्रवोचं यः यो वोचं यः पार्थिवानि यो वोचं यः पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि यो यः पार्थिवानि विममे पार्थिवानि विममे रजागुंसि विममे पार्थिवानि विममे रजागुंसि विममे रजागुंसि यो रजागुंसि विममे रजागुंसि यः मम इति विममे यो रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि यो अस्कभायत् यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थम् सधस्थमुत्तरमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थं विचक्रमाणः सधस्थं विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा विचक्रमाणः सधस्थगुं सधस्थं विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगायस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधोरुगायो विष्णोर्विष्णोरुगायस्त्रेधा त्रेधोरुगायो विष्णोः उरुगायो विष्णोर्विष्णोरुगाय उरुगायो विष्णोरराटं विष्णोरुगायो विष्णोरराटम् उरुगाय इत्युरुगायः रराटं विष्णोर्विष्णोरराटमस्य शिरराटं विष्णु
विष्णोर्विष्णोरराटमसि रराटमस्यसि रराटगुं रराटमसि विष्णोर्विष्णोरसि रराट